सर्वेभ्यो नमो नमः। मम नाम विचित्रां प्रसाद अस्ति। अहं बेगमपेट स्थित चिन्मया विद्यालये चतुर्थकक्षायां पठामि। अद्य अहं श्रीमद्भगवद्गीतायां श्लोकान् वदामि। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः पुरुषोत्तमयोगः। श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्रावुरव्ययम् चन्द्रांसि यस्य पर्णानि यस्य चक्षुस्पर्शनं च रसनं प्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उक्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति